दशकं 26 गजेन्द्रमोक्षः। इन्द्रद्युम्नः पाण्ड्यखण्डाधिराजः त्वत्भक्तात्मा चन्दनाद्रौ कदाचित् त्वत्सेवायां मग्नधीरालुलोके नैवागस्त्यं प्राप्तमातिथ्यकामम् कुम्भोद्भूतिः संवृतक्रोधभारः स्तब्धात्मा त्वं हस्तिभूयं भजेति शप्त्वा तैनं प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्वं त्वत्स्मृति व्यक्तिधन्यम् दुग्धाम्बोदे मध्यभाजी त्रिकूटे क्रीडन् शैले यूतपोऽयं वशाभिः सर्वान् जन्तूनत्यवर्तिष्ठशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः स्वेनेस्तेम्ना दिव्यदेशत्वशक्त्या सोऽयं केदानप्रजानन् कदाचित् शैलप्रान्ते गर्मतान्तः सरस्यां यूतैः सार्धं त्वत्प्रणुन्नोभिरेमे तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि श्रान्तिदोषि स्वकानां त्वत्सेवायां वैभवत्तुर्निरोधम् युद्वय्यन्तं तं वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैकाग्र्यसिद्ध्यै नक्राक्रान्तं हस्तिवर्यं यदास्त्वम् आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तन्निर्विशेषात्मनिष्ठं स्तोत्रं श्रेष्ठं सोन्वगादिपरात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाद्यैर्नागमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगात् तार्क्ष्यारूढप्रेक्षितो भूपुरस्तात् हस्तीन्द्रं तं हस्तपद्मेन धृत्वा चक्रेण त्वं नक्रवर्यं यतारीः गन्धर्वेऽस्मिन् मुक्तशापे सहस्ती त्वत्सारुण्यं प्राप्यते दीप्यते स्म एतद्वृत्तं त्वां च मां च प्रगेयो गायेत्सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनं तेन सार्धं गतस्त्वं दिष्ट्यं विष्णो पाहि वातालयेश गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरु भगवन्नमस्ते। दशकं 27 क्षीराब्धिमन्थने कूर्मावतारश्च। दुर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृदिते शशापशक्रं काक्षान्तिस्त्वदितरदेवतां षजानां शापेन प्रतितजरेत निर्जरेन्द्रे देवश्वयसुरजिततेषु निष्प्रपेषु शर्वाद्या कमलजमेत्य सर्वदेवाः निर्वाणप्रभवसमं भवन्तमापुः ब्रह्माद्यै स्तुतमहिमा चिरं तदानीं प्रादुष्यन् वरदपुरपरेण दाम्ना हे देवादितिजकुलैर्विदाय सन्धिं पीयूषं परिमततेति पर्यशास्त्वम् सन्धानं कृतवति दानवैसुरौगे मन्थानं नयति मदेन मन्दराद्रिं भ्रष्टेऽस्मिन् बदरमिवोद्वहन् खगेन्द्रे सद्यस्त्वं विनिहितवान् पयःपयोदौ आधाय द्रुतमत वासुकिम्बरत्रां पातोदौ विनिहित सर्वबीजजाले प्रारब्धे मतनविदौ सुरासुरैस्तैः यज्जात्वं भुजगमुखे करोऽसुरारीन् क्षुब्धाद्रौ क्षुभितजलोदरे तदानीं दुग्धाब्धौ गुरुतरभारतो निमग्ने देवेषु व्यतिततमेषु तत्प्रियैषी प्राणैषी कमटतनुं कठोरपृष्ठाम्
वज्रातिस्थिरतरकर्परेण विष्णो विस्तारात् परिगतलक्षयोजनेन अम्बोदे कुहरगतेन वर्ष्मणा त्वं निर्मग्नं क्षितिधरनाथमुन्निनेत उन्मग्ने झटिति तदा दरादरेन्द्रे निर्मेतुर्दृढमिह सम्मदेन सर्वे आविश्यद्वितयगणेऽपि सर्पराजे वैवश्यं परिशमयन्न विवृतस्तान् उद्दाम भ्रमणजवोन्नमद्गिरीन्द्र न्यस्ते कैस्तिरतरहस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादय प्रमोदाद् उद्भ्रान्तानुनुरुपातपुष्पवर्षाः दैत्यौगे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्यात् तव किल देववारिवाहाः प्रावर्षन्नमरगणान्न दैत्यसङ्गान् उद्भ्राम्यत् बहुतिमिनक्रचक्रवाले तत्राब्दौ चिरमतितेऽपि निर्विकारे एकस्त्वं करयुगकृष्टसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात्। दशकं 28 लक्ष्मी स्वयंवरः। गरलं तरालनं पुरस्ताज्जलदेरुद्विजिकालकालकूटम् अमरस्तुतिवादमोदनिघ्नो गिरिशस्त्रन्निपपौ भवत्प्रियार्तम् विमतत्सु सुरासुरेषु जाता सुरभिस्तां ऋषिशून्यदास्त्रिदामन् हयरत्नम् अभूदते बरत्नं द्युतरुश्चाप्सरसत्सुरेषु तानि जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी अमलामवलोक्ययां विलोलः सकलोऽपि स्पृहयां बभूव लोकः त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकां व्यतारीत् सकलोपहृताभिषेचनीयैः ऋषयस्तां श्रुतिगीर्भिरभ्यचिञ्चन् अभिषेकजलानुपातिमुग्ध त्वदपाङ्गैः स्वभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहार प्रमुखैस्ताममरादयोन्वभूषन् वर्णस्रजमाक्तभृङ्गनादां ददति सा कुचकुम्भमन्दयाना पदशिञ्चितमञ्जनूपुरा त्वां कलितव्रीलविलासमाससाद गिरिशद्रुहीणादि सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला उरसा तरसा ममानिथैनां भुवनानां जननीमन्यभावां त्वदुरो विलसक्तदीक्षणश्री परिवृष्ट्या परिपुष्टमास विश्वम् अतिमोहनबिभ्रमा तदानीं मदयन्ती खलु वारुणी निरागात् तमसः पदवीमदास्त्वमेनाम् अतिसम्माननया महासुरेभ्यः तरुणाम्बुदः सुन्दरस्तदा त्वं ननु धन्वन्तरीरुतिथो अम्बुराशे अमृतं कलशे वहन् कराभ्याम् अखिलार्तिं हरमारुतालयेश। दशकं 29 मोहिनी अवतारः। उद्गच्छस्तव करादमृतं हरत्सु दैत्येषु तान् शरणाननुनीय देवान् सद्यस्थिरोदधि तदेव भवत्प्रभावात् उद्यत्स्वयूतकलहादिति च बभूवुः श्यामामृचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरां त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुला प्रतिययुत्स्वदुरोजकुम्भे का त्वं मृगाक्षि विभजस्व सुधामिमाभिः आरूढरागविवशानभियाचतो मून् विश्वस्य ते मयि कथं कुलटास्मि दैत्याः इत्यालपन्नपि सुविश्वसिता नतानि हि
मोदात् सुधा कलशमेषु ददत्सु सा त्वं दुश्चेष्टितं मम सहत्वमिति ब्रुवाणा पङ्क्तिप्रभेदविनिवेशितदेवदैत्या लीलाविलासगतिभिः समदाः सुधां ताम् अस्माश्रियं प्रणयिनीत्यसुरेषु तेषु जोषं स्थितेष्वत समाप्य सुधां सुरेषु त्वं भक्तलोकवशगो निजरूपमेत्य स्वर्भानुमर्दपरिपीतसुदं व्यलावीः त्वत्तः सुदाहरणयोग्यफलं परेषु दत्त्वा गते त्वयि सुरैः खलु ते व्यगृह्णन् घोरे तमूर्च्छति रणे बलिदैत्यमाया व्योमोहिते सुरगणे त्वमिहाविरासीः त्वं कालनेमिमतमालिमुखान् जगन्थ शक्रो जगान बलिजम्बवलान् सपाकान् शुष्कार्धदुष्करवदे नमुचौ चलूने तेनेन नारदगिरान्यरुणोरणं त्वम् योषावपुर्दनुजमोहनमाहितं ते श्रुत्वा विलोकनकुतूहलवान् महेशः भूतैः समं गिरिजया च गतः पदं ते स्तुत्वा ब्रवीदभिमतं त्वमतो तिरोदाः आरामसीमनि च कन्दुकदातलीला लोलायमाननयना कमनीं मनोज्ञां त्वामेष वीक्ष्य विगलद्वसना मनोभू वेगादनङ्गरिपुरङ्गसमालिलिङ्गम् भूयोऽपि विद्रुतवतीमुपधाव्य देवो वीर्यप्रमोक्षविकसत्परमार्थबोधः त्वन्मानितस्तव महत्त्वमुवाच देव्यै तत्तादृशस्त्वमववात निकेतनाथ स्वामी शरणमय्यप्प गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरु भगवन्नमस्ते। दशकं 30 वामनावतारः। शक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनुः क्रतुवर्तितोष्म विक्रान्तिमान् भयनिलीन सुरां त्रिलोकीं चक्रे वशे स तव चक्रमुखादपीतः पुत्रादिदर्शनवशाददितिर्विषण्णा तं काश्यपं निजपतिं शरणं प्रपन्ना त्वत्पूजनं तदुदितं हि पयोव्रताख्यं सा द्वादशागमचरत् त्वयि भक्तिपूर्णा तस्यावधौ त्वयि लीनमतेरमुष्याः श्यामश्चतुर्भुजवपुः स्वयमाविरासीः नम्रा च तामिह भवत्तनयो भवेयं गोप्यम् अदीक्षणमिति प्रलपन्नयासीः त्वं काश्यपे तपसि सन्निधदत्तदानीं प्राप्तोऽसि गर्भमदिते प्रणुतो विधात्रा प्रसूत च प्रकटवैष्णवदिव्यरूपं सा द्वादशी श्रवणपुण्यदिने भवन्तम् पुण्याश्रमं तमभिवर्षति पुष्पवर्षै हर्षाकुले सुरकुले कृततूर्यघोषे बद्ध्वाञ्जलिं जय जयेति नुतः पितृभ्यां त्वं तत्क्षणे पटुतमं वटुरूपमादाः तावत् प्रजापतिमुखैरुपनीयमौञ्जी दण्डाजिनाक्षवलयादिविरच्यमानः देदीप्यमानवपुरीश कृतग्निकार्यः त्वं प्रास्थिता बलिगृहं प्रकृताश्वमेधम् गात्रेण भाविमहिमोचितगौरवं व्यावृण्वतेन धरणीं चलयन्नयासीः छत्रं परोष्मतिरणार्तमिवाददानो दण्डं च दानवजनोष्विव सन्निधातुम् तां नर्मदोत्तरतटे हयमेधशालाम् आसेदुषि त्वयि रुचा तव रुद्धनेत्रैः भास्वान् किमेष दहनो नु सनत्कुमारः योगी नु कोऽयमिति शुक्रमुखे शशङ्के
आनीतमाशु भृगुभिर्महसा विभूतैः त्वां रम्यरूपमसुर पुलकावृताङ्गः भक्त्या समेत्य सुकृति परिनिज्य पादौ तत्तोयमन्वधृतमूर्धनि तीर्थतीर्थम् प्रह्लादवंशजतया क्रतुभिर्द्विजेषु विश्वासनोऽनुतदिदं दितिजोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोऽभिलाल्यं सत्वं विभो कुरु पुरालय पालयेताः।